ओम मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तद्धितेषु प्राग्द्वितीयप्रकरणे अथवा यदधिकारप्रकरणे भवामः। प्रकरणस्यास्य द्वितीयः पाठः गतपाठः अस्माकं क्रमे सम्पन्नः। तस्मिन् पाठे सर्वादौ वयं सूत्रं पठितवन्तः विध्यत्यधनुषा इति। द्वितीयान्ताद् विध्यति इत्यर्थे यत् स्यात् स चेत् तत्र धनुः करणम् इति अस्माभिः पठितं। न चेत् तत्र धनुः करणं, स चेत् धनुः करणमिति न, अन्यथा तु अपेक्षितार्थविरोधो स्यात्, विरोधो भवेत्। तर्हि तत्र पादौ विध्यन्ति पद्याः शर्कराः इति उदाहरणम् अस्माभिः साधितं। तदनन्तरं धनगणं लब्धा इति सूत्रम् अस्माभिः पठितं। तत्र धनं लब्धा गणं लब्धा इत्यस्मिन् अर्थे यत् प्रत्ययः धन्यः गण्यः इति रूपद्वयं साधितं। ततः अन्नाण्णः इति सूत्रं पठितं। तत्र अन्नं लब्धा इत्यस्मिन् अर्थे अणप्रत्ययः आम्नः इति रूपं साधितं। वशङ्गतः इति अग्रिमं सूत्रं पठितं। वशङ्गतः इत्यस्मिन् अर्थे वश इति शब्दात् द्वितीयान्तात् यत् प्रत्यये सति वश्यः इति रूपं साधितं। वश्यः परेच्छानुसारी इति तत्र अस्माभिः साधितं। ततः परं पदमस्मिन् दृश्यम् इति सूत्रं तत्र पठितं। अस्मिन् पदं दृश्यम् इत्यस्मिन् अर्थे यत् इति प्रत्ययः भवति। पद्यः कर्दमः इति रूपं तत्र साधितं। नातिशुष्कः इत्यर्थः, नाम तादृशः कर्दमः यः अतीव शुष्को न भवति, सामान्यः भवति इति। नाम यस्य उपरि पादः पतति चेत् पादस्य चिह्नं द्रष्टुं शक्येत तथा। ततः परं मूलमस्यावर्हि इति सूत्रम् अस्माभिः पठितं। तत्र अस्य मूलम् आबर्हिः इति इत्यस्मिन् अर्थे तत्र मूलम् आबर्हिः येषां ते मूल्याः मुद्गाः। मूल इति तत्र मूल इति प्रथमान्तात् तत्र यत् इति प्रत्ययः भवति इति तस्य अर्थः अस्माभिः दृष्टः। तत्र प्रथमान्तादेव मूलशब्दात् षष्ठ्यर्थे औत्सर्गिकः यत् इति प्रत्ययः भवति इति तस्य अर्थः। अतः मूल्याः इति रूपं तत्र साधितं। मुद्गाः इत्यस्य तत्र विशेषणत्वेन मूल्याः इति पदम् अस्माभिः पठितं। मूल्याः मुद्गाः इति। ततः अग्रिमं तत्र सूत्रम् अस्माभिः पठितं। संज्ञायां धेनुष्या इति। नाम धेनुष्या इति शब्दः तत्र निपातितः यत् प्रत्ययान्तः। तत्र धेनुशब्दस्य श्वगागमः यत् प्रत्ययश्च स्वार्थे निपात्यते। संज्ञायां धेनुष्या बन्धके स्थिता। एवं खलु। अधमरणस्य गौः उत्तमरणेन स्वगृहे आनीय बद्धा तस्य क्षीरादिना प्रदत्तस्य ऋणस्य अपाकरणाय अथवा ग्रहणाय प्रतिग्रहणाय तत्र आनीता धेनुः गृहे या बद्धः भवति सा धेनुष्या इत्युच्यते इत्यस्य अर्थः अपि अस्माभिः दृष्टः। गृहपतिना संयुक्ते इत्यस्मिन् अर्थे तत्र ञः इति प्रत्ययः भवति इति गृहपतिना संयुक्ते ञः इति सूत्रेण अस्माभिः पठितं।
तत्र गृहपतिर्यजमानः तेन संयुक्तः अग्निः गार्हपत्यः भवति इति च तत्र रूपं साधितं। तदनन्तरं सूत्रम् आरब्धम् अस्माभिः नव्यो धर्मविषमूलमूलसीतातुलाभ्यस्तार्यतुल्यप्राप्यवध्यानाम्य समसमितमितेषु इति। तत्र नाम नौवयस्धर्म विषमूलमूलसीतातुला एतेभ्यः अष्टभ्यः क्रमात् तार्ये तुल्ये प्राप्ये वध्ये आनाम्ये समे समिते संमिते इत्यादिषु च अर्थेषु तत्र यत् इति प्रत्ययः भवति इति अस्माभिः पठितं। तत्र उदाहरणत्रयं साधितं। नावातार्यन्नाद्यं वयसातुल्यः वयस्यः इति उदाहरणद्वयं वस्तुतः साधितम्। अग्रिमं तु साधनीयं वर्तते। व्याख्यायां च अन्तिमा पङ्क्तिः इत्थमासीत् वयसातुल्य इति मित्रे एव प्रत्ययः न तु शत्रौ संज्ञाधिकारात् इति अपि तत्र उक्तम्। वयस्य शब्दः मित्रार्थे एव प्रयुज्यते, शत्रोरर्थे नोपयुज्यते इति कृत्वा नाम संज्ञा अत्र रूढ्या ये शब्दाः लभ्यमानाः वर्तन्ते ते एव अत्र अस्मिन् अधिकारे ग्राह्याः इति पूर्वं व्याख्यात्रा सूचितम्। एवं खलु। ततः एतावान् भागः अथवा विषयः अस्माभिः गते पाठे पठितः। अयं च द्वितीयः पाठः प्रकरणस्य अस्य प्रवृत्तः। अधुना तावत् अग्रिमः पाठः प्राग्द्वितीयप्रकरणस्य अथवा यदधिकारप्रकरणस्य अस्य भवति। तत्र आरब्धः तृतीयः पाठः आरब्धः भवति। तत्र तदेव नौवयो धर्मविषमूलमूल इत्यादिसूत्रस्य अग्रे यानि उदाहरणानि यानि अवशिष्टानि वर्तन्ते तानि उदाहरणानि इदानीम् अस्माभिः द्रष्टव्यानि वर्तन्ते। वयसशब्दात् परं सूत्रे धर्म इति शब्दः वर्तते। तद्विषये कथयति मूले धर्मेण प्राप्यं धर्म्यं, यतः तत्र तृतीयशब्दः अतः तृतीयेन अर्थेन सह एव अस्य सम्बन्धः। तृतीयश्च अर्थः तत्र प्राप्यार्थो भवति। अतः धर्मेण प्राप्यं धर्म्यम् इति भवति। समीचीनं। ततः किमपि नास्ति, धर्मशब्दात् यत् प्रत्ययः प्राप्यार्थे, धर्मेण प्राप्यं भवति धर्म्यम् इत्युच्यते। ततः परं विषयेण वध्यो विषयः इत्युच्यते। तत्र विषशब्दः चतुर्थस्थाने भवति सूत्रे। चतुर्थश्च अर्थः तत्र वध्यार्थः भवति। अतः विष्यः अयं कंसः विष्यः, विषं दत्त्वा अस्य हननम्, अस्य वधः हननं कर्तव्यम् इत्युच्यते। अग्रिमशब्दः मूल इति शब्दः वर्तते। तद्विषये व्याख्यात्रा उच्यमानं वर्तते। एवं खलु। मूलशब्द एवं मूलेन आनाम्यं मूल्यं, तत्र व्याख्याता कथयति मूलेन आनाम्यम् अर्थात् यत् सम्प्राप्तं भवति। कथयति अग्रे मूलेन आनाम्यमिति व्याख्यातारं पश्यन्तु। पटादेः उत्पत्त्यर्थं वणिग्भिः विनियुक्तं द्रव्यं मूलम्। आदौ मूलविषये उच्यते। पटादेः
उत्पत्त्यर्थं वणिग्भिः विनियुक्तं द्रव्यं यद्भवति तद् मूलमित्युच्यते। एवं खलु। तेन सह यदधिकं द्रव्यम् आनम्यते, सम्प्राप्यते, स्वीक्रियते वा, विक्रेतुः सम्मतिकरणेन लभ्यते, तन्मूल्यम् इत्यर्थः। तद्मूल्यम् इत्युच्यते। एवं किल। ततः कथयति, लोकास्तु विक्रेतुर्लब्धं सर्वं द्रव्यं मूल्यमिति व्यवहरन्ति। लोके तु भिन्नः एव अर्थः खलु। विक्रेतुर्लब्धं सर्वं द्रव्यं तत् मूल्यम् इति उच्यते। सर्वादौ वयं क्रेतुं यदि गच्छामः, पृच्छामः, किं मूल्यं भोः अस्य मूल्यं किम् इति पृच्छामः। एवं खलु। परन्तु तत्र पूर्वमुक्तं न, वणिग्भिः पटादेः, नाम पटादीनि यानि वस्तूनि, अथवा पटादेः यः सर्वपदार्थः, एवं खलु, तस्य उत्पत्त्यर्थं विनियुक्तं यद् द्रव्यं भवति तद् मूलमित्युच्यते। एवं खलु। लोकास्तु अग्रे लोकास्तु विक्रेतुः लब्धं सर्वं द्रव्यं, न विक्रेतुः सकाशात् लब्धं यद्भवति तत्सर्वमपि द्रव्यं मूलम् इत्येवं रीत्या व्यवहरन्ति। तत्र लक्षणा बोध्या, तत्र लक्षणया एतादृशः अर्थः निर्वाह्यः। वस्तुतः तु अर्थः स एव भवति यः पूर्वमुक्तः। पटादेः उत्पत्त्यर्थं वणिभिः विनियुक्तं द्रव्यं मूलं भवति इत्येवं रीत्या यदुक्तं तत्। कथयति, सा च साम्प्रतिकी निरूढा वा, साम्प्रतिकी नाम अधुना आधुनिके काले प्रयुज्यमाना निरूढा लक्षणा सा भवति इति। लक्षणायाः एव भेदविशेषः निरूढा लक्षणा, नाम निरूढ्या लक्षणया तत्र लोके यः व्यवहारः मूल्यशब्देन क्रियमाणः वर्तते सः निर्वाह्यः इति। लक्षणया तु बहूनि कार्याणि सिद्ध्यन्ते। अत्रापि अस्य शब्दस्य अर्थनिर्वाह्यः लक्षणया कर्तव्यः इति भावः। इति कश्चन विशेषः अत्र व्याख्यात्रा अस्ति उच्यमानः। अग्रे शब्दः पुनः द्वितीयः शब्दः वर्तते, मूलशब्दः। एवं खलु। तस्य उदाहरणं मूलेन समः मूल्यः इति। तत्र भिन्नार्थे मूलशब्दः प्रयुक्तः भवति। यत् मूलं वर्तते तेन समः, तेन समानः, एवं खलु। तस्मिन् अर्थे यत् प्रत्ययः, रूपं तत्रापि समानमेव भवति। मूल्यः इत्येव। मूलेन आनाम्यं यद् भवति तद् मूल्यं भवति, मूलेन समः अर्थात् तुल्यः यः भवति सः मूल्यः भवति इति। शब्दः समानः, प्रत्ययोऽपि समानः, अर्थे भेदः। एवं खलु। एकत्र समार्थः अपेक्षितः, अपरत्र तु आनाम्यार्थः अपेक्षितः इति भावः। समीचीनम्। अग्रे उच्यते, अग्रिमः शब्दः तत्र भवति सूत्रे सीता। सीतयेति मूले पश्यन्तु किमुक्तं, सीतया समितं सीत्यन् क्षेत्रम्। एवं खलु। तत्र समितार्थः वर्तते। एवं किल। सीता तत्र हलस्यापि नामान्तरम् उच्यते, पृथिव्याः अपि नामान्तरं भवति। सीतया समितं, हलेन तत्र समीकृतं यद्वर्तते, समतलीकृतं यत् क्षेत्रं वर्तते तत् क्षेत्रं सीत्यं भवति। तत्र सीता इति शब्दात् यत् इति प्रत्ययः भवति। यति सति सीता इत्यत्र यः आकारः वर्तते, तकारोत्तरवर्ती यः आकारः वर्तते, तस्य आकारस्य लोपः भवति। सीत्य, सुअं सीत्यम् इति रूपं तत्र भवति सिद्धं। सम्यक्।
ततः तुलया संमितं तुल्यम् इति तुला इति शब्दः अन्तिमः वर्तते सूत्रे, स च तुल्यार्थे नैव संमितार्थे। सप्तमः अर्थः कः? समितार्थः। अष्टमः अर्थः कः? संमितार्थः। समितसंमितयोः भेदः। एवं खलु। तर्हि तुलया संमितं, संमितं नाम तदेव समानभागीकृतम्। अतः तुलया संमितं तुल्यं भवति। अत्र तुला इति शब्दात् यति सति तदेव आलोपः भवति। तुल्या तुल्यासु अं तुल्यम् इति रूपं तत्र भवति सिद्धम्। व्याख्याता कथयति तुलया धटा, तया उन्मितम् इत्यर्थः। धटा वा घटा वा? घटः तु न स्यात्, धटा इत्येव स्यात् इति भाति। कोशः सकृत् अत्र द्रष्टव्यः। धकारवत् तत्र दृश्यते, अतः सन्देहो जायते। धटः इति शब्दस्तु वर्तते। तुला, आम् आम् सम्यक्। तर्हि स्त्रीलिङ्गे अपि स्यात् इति उच्यते। तुला धटा, एवं धकारः एव अस्ति। तदेव तुलायाः एव नामान्तरं भवति धटा इति। तया संमितम् उन्मितम् अर्थात् समानभागीकृतम् एवं खलु। अथवा तोलनं तस्य कृतम् इति भावः। तत्तुल्यम् इत्युच्यते इति इमानि उदाहरणानि अस्य सूत्रस्य भवन्ति। अयञ्च विशेषः एतावानेव अस्मिन् सूत्रे वर्तते। सम्यक्। ततः अत्र वयम् अग्रिमं सूत्रं पठामः। अग्रिमं सूत्रं भवति एवं धर्मपथ्यर्थन्यायादनपेते इति। तत्र धर्मपथ्यर्थन्यायात् इति पञ्चमी विभक्तेः एकवचनान्तम् इदं रूपं भवति। ततः अनपेते इति सप्तम्यन्तं भवति। सप्तमी विभक्तेः एकवचनान्तं भवति। तत्र विग्रहः धर्मश्च पन्थाश्च अर्थश्च न्यायश्च धर्मपथ्यर्थन्यायं तस्मात् धर्मपथ्यर्थन्यायात् पञ्चमी विभक्तेः समाहारद्वन्द्वः अत्र भवति। तस्य एकवचने पञ्चमी विभक्तेः एकवचने इदं रूपं भवति इत्युक्तमेव। अनपेतम् अनपेते द्वितीयं पदमस्ति। न अपेतम् अनपेतं तस्मिन् अनपेते न तत्पुरुषसमासो भवति। औत्सर्गिकः यत् समीचीनं तद्धिताः प्रत्ययः परश्च ज्ञाप्रातिपदिकात् समर्थानां प्रथमाद्वा एते च अधिकाराः अत्र लभ्यन्ते, आयान्ति, अनुवर्तन्ते इति भावः। अग्रे उच्यते धर्म पथिन अर्थ न्याय एभ्यः अनपेतम् इत्यर्थे यदित्यर्थः नाम एतेभ्यः प्रातिपदिकेभ्यः अनपेतम् अपेतम् अनपेतम् अपेतं नाम पृथक्, अनपेतं न पृथक् एवं खलु वा न? अथवा अनुकूलम् उदाहरणेषु इतोपि स्फुटीभविष्यत्यर्थः। अनपेतम् अनुकूलमित्यपि वक्तुं शक्नुमः, अपेतं प्रतिकूलम्। अस्तु अग्रे गच्छति औचित्यात् पञ्चम्यन्तेभ्यः इति लभ्यते। नाम एतेभ्यः औचित्यात् नाम विभक्तेः औचित्यात्, विभक्तेः अत्र औचित्यप्रसङ्गात् पञ्चम्यन्तेभ्यः इति लभ्यते। नाम पञ्चम्यन्तेभ्यः एतेभ्यः अत्र
तत्र यत् इति प्रत्ययः भवति। अस्तु, तत्र अग्रे कथयति धर्मादनपेतम् इति। एवं खलु? तत्र प्रथमम् उदाहरणं दत्तं खलु, धर्मादनपेतं धर्म्यं। कथयति अप्रच्युतम् इत्यर्थः। अपेतं च्युतम् अथवा अपेतं प्रच्युतम्, अनपेतम् अप्रच्युतं। तदेव यद् नाम धर्मात् यद् प्रच्युतं नास्ति, च्युतं नास्ति, पतितं नास्ति इत्यर्थः। नाम धर्मानुकूले मार्गे वर्तते, तद्धर्म्यम् इति वदति। नाम धर्मात् यद् न पतितं वर्तते तद्धर्म्यम् इति भवति। अतः धर्मशब्दात् तदेव यत् प्रत्ययः अलोपे सति यस्येत् चेत्यनेन धर्म य धर्म्य सुप्रत्ययः अन्पूर्वरूपादिकं च विधाय धर्म्यम् इति रूपं सिद्धं भवति। सम्यक्। एवमेव पथ्यं, पथः अनपेतं पथ्यम् इति भवति। पथिन् इति शब्दात् नकारान्तात् यत् इति प्रत्ययः तत्र भवति। एवं खलु? नस्तद्धिते इत्यनेन इन् इति टिभागः यः वर्तते तस्य लोपो भवति। पथ् य पथ्य सु अं पूर्वरूपं च विधाय पथ्यम् इति रूपं सिद्धं भवति। धर्मपथ्य पथ्यर्थ, तत्र अर्थशब्दोऽपि वर्तते खलु, अर्थात् अनपेतम् इति। एवं खलु? तत्र अर्थ इति शब्दात् अनपेतार्थे यत् प्रत्ययः अर्थ य अर्थ्य सु अं पूर्वरूपं च विधाय अर्थ्यम् इति रूपं भवति सिद्धम्। ततः न्याय्यं, न्यायादनपेतं, तत्र व्याख्याता अस्ति कथयन् न्यायादनपेतं न्याय्यं, न्यायशब्दात् तत्र यत् प्रत्यये सति न्याय्यं, न्याय य यकारोत्तरवर्तिनः एवं सत्यं, यकारोत्तरवर्तिनः अकारस्य लोपः न्याय य न्याय्य सु अं पूर्वरूपं च विधाय न्याय्यम् इति रूपं भवति। सम्यक्। एतावान् विशेषः अस्मिन् सूत्रे वर्तते। इदानीं वयम् अग्रिमं सूत्रं पठामः। अग्रिमं च सूत्रं वर्तते एवं छन्दसो निर्मिते इति। एवं छन्दसः, छन्दस् इति शब्दस्य पञ्चमी विभक्तेः एकवचनान्तं भवति रूपं छन्दसः इति। निर्मिते, निर्मिते इति प्रथमाविभक्तेः एकवचनान्तं रूपं भवति। ततः प्रकृते औत्सर्गिकः यत् तद्धिताः प्रत्ययः परश्च ज्ञाप्रातिपदिकात् समर्थानां प्रथमाद्वा एते च अनुवर्तन्ते। सम्यक्। तत्र सूत्रार्थः उच्यते। मूले तु नोक्तः, व्याख्यात्र उच्यते वा? उच्यते, पश्यामः। छन्दश्शब्दात् तृतीयान्तात् निर्मिते अर्थे यदित्यर्थः। निर्मिते अर्थे यत् इति प्रत्ययो भवति इत्यर्थः। सम्यक्। अतः तत्र मूले उदाह्रियते छन्दसा निर्मितं छन्दस्यम्। छन्दसा यन्निर्मितं भवति नाम स्वेच्छया इच्छया वा यन्निर्मितं भवति तत् छन्दस्यम् इति भवति। छन्दसि इति शब्दात् यति सति यत् प्रत्यये सति छन्दसि य छन्दस्य सु अं पूर्वरूपं च विधाय छन्दस्यम् इति सिद्धं भवति। सम्यक्। ततः अग्रे भवति तत्र इच्छया कृतं, मूले उक्तम् इच्छया कृतमित्यर्थः, अर्थः उक्तः मूले। कथयति छन्दश्शब्दः इच्छावाची इति भावः। छन्दश्शब्दः इच्छावाचकोऽपि वर्तते। एवं खलु? तत्र उच्यते अग्रे छन्दः पद्येऽभिलाषे च इत्यमरः। नाम पद्यार्थेऽपि छन्दश्शब्दः प्रयुज्यते।
अभिलाषार्थेऽपि छन्दश्शब्दः उपयुज्यते नपुंसकलिङ्गे। इदं मम छन्दः अर्थात् एषा मम इच्छा, अथवा इदं मम छन्दः अर्थात् इदं मम पद्यं मया रचितम् अथवा मया पठितं किमपि। अर्थद्वये छन्दश्शब्दः उपयुज्यते इति स्मर्तव्यं। सम्यक् इति एतावान् विशेषः अस्मिन् सूत्रे भवति। ततः अग्रे वर्तते सूत्रम् उरसोञ्च इति। तत्र उरसः इति एकं पदं भवति, पञ्चम्यन्तं भवति, पञ्चमीविभक्तेः एकवचनान्तं भवति। अण् इति प्रथमान्तं विधीयमानं प्रथमान्तं भवति। च इति तत्र अव्ययपदं भवति। सम्यक् तत्र औत्सर्गिकः नैव, छन्दसो निर्मिते इत्यस्मात् सूत्रात् निर्मिते इत्यस्य अनुवर्तनं भवति। औत्सर्गिकः यत् तद्धिताः प्रत्ययः परश्च ज्ञाप्रातिपदिकात् समर्थानां प्रथमाद्वा एते च अत्र सर्वेपि अनुवर्तन्ते। सम्यक् सूत्रार्थः व्याख्यात् मूले तत्र उच्यते चाद्यत् नाम सूत्रे नाम एतेन सूत्रेण अणप्रत्ययस्तु विधीयते। नाम अण अयम् औत्सर्गिकस्य यतः अपवादः, परन्तु अणपि एतेन विधीयते। तस्य च नैव अण विधीयते, परन्तु यदपि एतेन विधीयते। कुतः? तस्य च चकारग्रहणेन ग्रहणं भवति। सूत्रे चकारग्रहणं कृतं खलु, तेन यतः अपि ग्रहणं भवति इति। अतः प्रत्ययद्वयम् उरस् इति शब्दात् अत्र सम्पन्नं भवति। सूत्रार्थः उच्यते तृतीयान्तान् निर्मिते इत्यर्थे इति शेषः। नाम तृतीयान्तात् निर्मिते इत्यस्मिन् अर्थे उरस् इति शब्दात् अणप्रत्ययः यत् इति प्रत्ययश्च भवति इति भावः। सम्यक् उदाह्रियते उरस्येति मूले पश्यन्तु। उरसा निर्मितः पुत्रः औरसः उरस्यः। उरः तत्र वक्षसः नामान्तरं भवति खलु कोशेषु अथवा पर्यायेषु, एवं किल। वक्षस्थलं वक्षसः नामान्तरं भवति। तर्हि तेन निर्मितः पुत्रः औरसः भवति। उरस् इति शब्दात् अणप्रत्ययः आदिवृद्धिः औरस् औरस् औरस सुप्रत्ययः सस्यऋत्वे विसर्गसति औरसः इति सिद्ध्यति। एवञ्च यत्प्रत्यये पक्षे तत्र उरस् उरस्य सुप्रत्ययः सस्यऋत्वे विसर्गे सति उरस्यः इति रूपं च सिद्धं भवति। सम्यक् ततः नाम कोऽर्थः, कथं तत्र उरसा पुत्रः निर्मितः नाम कोऽर्थः, कथं सम्भवति? उरसा पुत्रनिर्माणं सम्भवति वा? तत्र भावः एषः, अर्थात् तत्र शास्त्रीयविधिना परिणीता भवति या, अर्थात् पत्नी भार्या, तस्यां स्वेच्छया उत्पादितः पुत्रः औरसः उरस्यः वा भवति। उरश्शब्दः अत्र स्वेच्छार्थे वस्तुतः लक्षणया ग्राह्यः। यदा वदामः वयं खलु एतत् कार्यं तु अहं हृदयेन करोमि, नाम उरसा तत्र हृदयार्थे उरश्शब्दः अत्र वक्तुं शक्यः लक्षणया। साक्षात् अर्थस्तु वक्षस्थलम्, अर्थात् इच्छार्थे अत्र उरश्शब्दः प्रयुक्तः वर्तते इति भावः। स्वेच्छया अस्यां भार्यायाम् उत्पादितः पुत्रः औरसः अथवा उरस्यः इति भावः। सम्यक् व्याख्याता कथयति अंगात् संभवति हृदयात् अधिजायसे इति श्रुतेरिति भावः। श्रुतौ एवं श्रूयते, नाम अंगात् संभवसि हृदयात् अधिजायसे, नाम हृदयात् तव उत्पत्तिः भवति, नाम इच्छया। हृदयशब्दः अत्र इच्छार्थे वर्तते।
अङ्गानां तु विनियोगः भवत्येव पुत्राणां सन्ततेः उत्पादने। अतः सोऽपि अत्र भावः कथयति पुत्र इति संज्ञाधिकारः लब्धं संज्ञायाम् इति खलु आयातं। कुतः गृहपतिना संयुक्ते नैव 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 तन्न संज्ञायां धेनुष्या इत्यतः संज्ञायाम् इति आपादपरिसमाप्तिं यावत् गच्छति इत्युक्तं खलु। अतः पुत्रार्थे अत्र रूढः औरसः अथवा उरस्यः इति शब्दः इति भावः। सम्यक्। ततः अस्मिन् सूत्रे एतावानेव विशेषः। अग्रिमं सूत्रम् अधुना गच्छामः। सूत्रं वर्तते हृदयस्य प्रियः इति। हृदयस्य इति षष्ठ्यन्तं षष्ठीविभक्तेः एकवचनान्तं भवति। प्रियः इति प्रथमान्तं प्रथमाविभक्तेः एकवचनान्तं भवति। सम्यक्। प्रकृते औत्सर्गिकः यत् तद्धिताः प्रत्ययः परश्च ज्ञाप्रातिपदिकात् समर्थानां प्रथमाद्वा इति एते अनुवर्तन्ते। समीचीनं। सूत्रार्थः व्याख्यात्रास्ति उच्यमानः। किं कथयति? षष्ठ्यन्तात् हृदयशब्दात् प्रियः इत्यर्थे यत् स्यात् इत्यर्थः। हृदय इति शब्दात् कीदृशात्? षष्ठ्यन्तात् प्रियः इत्यस्मिन् अर्थे यत् प्रत्ययः वक्तव्यः। उच्यते मूले हृद्यो देशः। तर्हि हृदय इति शब्दात् यत् हृदय य। ततः किं सूत्रं पठितमस्माभिः पूर्वं समासेषु किं हृदयस्य हृल्लेखे दण्लासेषु इति हृदादेशः मूले एव उच्यमानमस्ति। अत्र पश्यन्तु, एतेन हृदादेशः भवति। नाम हृदय इति शब्दस्य स्थाने हृदि इति आदेशः भवति। हृदि या हृद्या, ततः टाप् प्रत्ययः अत्र लभ्यते, अत्र विधीयते। हृद्या नैव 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 देशः खलु। आं सुप्रत्ययः। हृद्य इति अकारान्तात् सुप्रत्यये सति हृद्यः इति देशः इत्यस्य विशेषणं सम्पद्यते इति भावः। सम्यक्। इति एतावानेव विशेषः अस्मिन् सूत्रे वर्तते। अग्रिमं सूत्रं पश्यामः। अग्रिमं सूत्रं वर्तते एवं बन्धने चर्षौ इति। तत्र बन्धने इति सप्तमी विभक्तेः एकवचनान्तं रूपं भवति। च इति अव्ययं भवति। ऋषौ इति पुनः अग्रे सप्तम्यन्तं पदं भवति। सम्यक्। व्याख्यात्रा अत्र किमपि नोक्तं, सूत्रसङ्कीर्तनं कृतं तावदेव, सूत्रनामसङ्कीर्तनं कृतं तावदेव। अस्तु, वयं व्याख्यास्यामः। मूले च उच्यमानानि वर्तन्ते उदाहरणानि। आदौ अत्र किं किम् अनुवर्तते तत् पश्यामः। हृदयस्य प्रियः इत्यस्मात् सूत्रात् हृदयस्य इत्यनुवर्तते। सम्यक्। ततः औत्सर्गिकः यत् तद्धिताः प्रत्ययः परश्च ज्ञाप्रातिपदिकात् समर्थानां प्रथमाद्वा इत्येतावच्च सर्वम् अनुवर्तते। मूले पश्यन्तु किं कथयति ग्रन्थकारः। हृदयशब्दात् षष्ठ्यन्तात् बन्धने यत् स्यात्, यत् स्यात् वेदेभिधेये इति वा? एवं खलु। सत्यं, वेदे विधेये बन्धने चर्षौ ऋषौ। आमां, ऋषौ इत्यतः अयम् अर्थः लब्धः खलु। ऋषिः नाम वेदः। वेदस्य नामान्तरं ऋषिः इत्यपि भवति। ऋषिः नाम वेदः। सम्यक्। अतः ऋष्यर्थे तत्र एवं भवति। नाम हृदयशब्दात् बन्धने, नाम वेदार्थः वेदे अभिधेये हृदयशब्दात् तत्रापि षष्ठ्यन्तात् शब्दात् बन्धने, बन्धनं तत्र गम्यमानं स्यात् यत् प्रत्ययः भवति। एवं खलु। उदाह्रियते, पश्यन्तु अग्रे। हृदयस्य बन्धनः हृद्यः मन्त्रः, तत्रापि वशीकरणमन्त्रः। एवं खलु। नाम हृदयस्य बन्धनः नाम हृदयस्य एव बन्धनं करोति
तादृशः अयं मन्त्रः नाम हृद्यः। तत्र हृदय इति शब्दात् यत् प्रत्ययः तदेव पूर्वं यत् सूत्रं स्मृतमस्माभिः हृदयस्य हृल्लेखदण्डासेषु तेन सूत्रेण हृदय इत्यस्य हृदादेशः भवति हृद्या एवं खलु। सुप्रत्ययः सस्य सति हृद्यः इति रूपं भवति सिद्धं। वशीकरणमन्त्रः अर्थात् हृदयस्य बन्धनं करोति अयं मन्त्रः। बन्धनं नाम बन्धने स्थापयति, तत्र विषयासक्तं न करोति, इन्द्रियाधीनत्वं न प्रापयति। अस्माकं हृदयम् अस्माकं वशे तिष्ठति यदि वयम् अस्य मन्त्रस्य पारायणं पाठम् अर्थम् अवगच्छामः, अर्थं च अवगत्य स्वकीये व्यवहारे आनयामः इति भावः। अतः तदेव यथा गायत्रीमन्त्रः वर्तते ॐ भूर्भुवः स्वः इत्यादि एवं खलु। तत्र मन्त्रे किं प्रार्थ्यते अस्माभिः, हे ईश्वर अस्माकं कृते अस्माकं या बुद्धिः वर्तते सा सन्मार्गगामिनी भवतु एवं खलु। अतः तत्र अयं यः मन्त्रः वर्तते सः तस्य मन्त्रस्य यदि वयं पारायणं पाठं वा कुर्मः तर्हि तस्य फलं किं, पारायणं पाठमेव पर्याप्तं न, अर्थमवगत्य आचरणे अपि तस्य आनयनं कर्तव्यम्। अतः तादृशोऽयं मन्त्रः हृद्यः मन्त्रः नाम अस्माकं हृदयस्य वशीकरणं करोति, नाम अस्माकं हृदयं वशे स्थापयति, तादृशः एषः मन्त्रः। तादृशे अर्थे च यत् प्रत्ययः अत्र भवति हृद्यः इति रूपम् अत्र सिद्धं भवति। बन्धने चर्षौ इत्यर्थे इति भावः। सम्यक् इति अभिप्रायः। एतावान् विशेषः अस्मिन् सूत्रे वर्तते। अग्रिमं सूत्रम् अधुना पश्यामः। सूत्रं वर्तते मतजनहलात् पुनः वदामि मतजनहलात् करणजल्पकर्षेषु मतजनहलात् करणजल्पकर्षेषु। सूत्रे द्वे पदे स्तः मतजनहलात् इत्येकं करणजल्पकर्षेषु इति चापरम् एवं खलु। मतजनहलात् इति पञ्चम्यन्तम् अस्ति। कथं विग्रहः मतञ्च जनश्च हलश्च मतजनहलं समाहारद्वन्द्वः तस्मात् मतजनहलात् करणजल्पकर्षेषु इति सप्तम्यन्तं। करणञ्च जल्पश्च कर्षश्च करणजल्पकर्षाः तेषु करणजल्पकर्षेषु इतरेतरयोगद्वन्द्वः अस्मिन् पदे भवति समासः एवं खलु। ततः प्रकृतसूत्रं प्रति औत्सर्गिकः यत् एवं खलु प्राग्हिताद्यत् तद्धिताः समर्थानां प्रथमाद्वा परश्च प्रत्ययः परश्च ज्ञाप्रातिपदिकात् इत्यादयः अधिकाराः लभ्यन्ते। सम्यक् कथयति यथासङ्ख्यम् एभ्यः एष्वर्थेषु यदिति शेषः। एभ्यः नाम केभ्यः, मत जन हल इति एतेभ्यः शब्देभ्यः यथासङ्ख्यं। यतः अत्र शब्दाः येभ्यः प्रत्ययाः विधेयाः तेऽपि त्रयः एव वर्तन्ते, येषु च अर्थेषु विधेयाः तेऽपि त्रयः एव अर्थाः वर्तन्ते, करणार्थः जल्पार्थः कर्षार्थश्च। अतः तेषु अर्थेषु अत्र यत् इति प्रत्ययः भवति इत्यर्थः। सम्यक्। तर्हि तत्र उदाह्रियते मूले कथयति मतं ज्ञानं कथयति मनधातोः भावे क्त इति भावः। मतम् इत्यत्र मनधातोः क्तप्रत्ययः भवति, नकारस्य लोपः भवति। कथयति मतं ज्ञानं तस्य करणं भावः, तस्य करणं भावः साधनं वा मत्यम्। प्रथमः अर्थः कः वर्तते, करणार्थः वर्तते खलु। तर्हि करणम् इत्यस्य एतावन्तः शब्दाः अर्थः गृहीतः, भावः अथवा साधनं तत्
मत्यं भवति। नाम नाम तत्र मतस्य करणं यद् भवति, मतस्य भावः वा यः भवति, मतस्य साधनं वा यद् भवति, तद् मत्यम् इति भवति इति भावः। कथयति करणं भावः साधनं वेति मूले कथयति क्रियधातोः भावे करणे वा ल्युटि करणशब्दः तेन जननक्रिया वा साधन क्षन्तव्यं जननक्रिया वा जननसाधनं वा विवक्षितम् इत्यर्थः इति। एवं खलु। नाम करणम् इत्यनेन जननक्रिया अथवा जननसाधनं विवक्षितं वर्तते इत्यर्थः वर्तते। क्रियानां भावः नाम क्रियाविशेष एव। एवं खलु। तर्हि मूले उक्तं मूले तस्य करणम् अर्थात् भावः इति। नाम करणम् इत्यस्य भावः इति अर्थः तत्र विवक्षितः। भावः नाम क्रिया इति। करणं क्रिया भवितुम् अर्हति। एवं खलु। तर्हि भावः इति मूले यः अर्थः उक्तः सः भिन्नः न वर्तते। करणम् इत्यस्यैव व्याख्यानं कृतं वर्तते मूले इति अर्थः। करणम् अर्थात् भावः साधनं वा जननसाधनं वा इति अर्थः। तर्हि तदेव मतस्य करणम् अर्थात् भावः अथवा मतस्य साधनम् इत्यस्मिन् अर्थे तत्र यत् प्रत्ययः भवति। मत्यं मत य अकारलोपः मत् य मत्य सु अम्पूर्वरूपादिकं च विधाय मत्यम् इति रूपं तत्र भवति सिद्धं। सम्यक्। ततः तत्र कथयति मत्यम् इति कथयति तद्विषये एव अग्रे इतोपि कथयन्नस्ति। ज्ञानस्य जननक्रिया जननसाधनं वेत्यर्थः। ज्ञानस्य जननक्रिया या भवति अथवा जननसाधनं यत्किमपि ज्ञानस्य जननक्रिया अपि भवितुमर्हति जननसाधनानि अपि बहूनि भवितुमर्हन्ति तत्तद् जननसाधनं मत्यम् इत्युच्यते। समीचीनम्। अग्रिमाणि च उदाहरणानि पश्यन्तु। जनस्य जल्पः जन्यः इति खलु उच्यते। जल्पः नाम तेषां कथनं यत्किमपि ते कथयन्ति वादरूपेण अथवा प्रवादरूपेण जल्पः सः जन्यः। जन नाम द्वितीयः अर्थः जल्पार्थः वर्तते खलु। द्वितीयश्च शब्दः जन अतः जन इत्यस्मात् शब्दात् जल्पार्थे यत् प्रत्ययः जन य नकारोत्तरवर्तिनः अकारस्य लोपः जन्य जन्य सुप्रत्ययः सस्य ऋत्वे विसर्गे सति जन्यः इति रूपं भवति। ततः हलस्य कर्षः हल्यः। तत्र हल इति शब्दात् यत् प्रत्ययः भवति हल् य हल य कर्षार्थे खलु। तर्हि तत्र नाम हलेन अत्र कर्षणं कृतं वर्तते अतः अयं कर्षः हलस्य वर्तते इति कर्षणं कर्षः। एवं खलु। अतः हलशब्दात् कर्षार्थे यति सति हल य अलोपः हल्य हल्य सुप्रत्ययः सस्य ऋत्वे विसर्गे सति हल्यः इति रूपं सिद्धं भवति। समीचीनम्। इति अयं विशेषः एतत् सूत्रगतो भवति। सम्यक्। अग्रे गच्छामः। अग्रिमं सूत्रं पश्यामः। सूत्रं वर्तते तत्र साधुः। तत्र इति त्रल् प्रत्ययान्तम् अव्ययं भवति। तत्र सप्तम्यास्त्रल् इत्यनेन तत्र सप्तम्यर्थकः अयं त्रल् विहितः भवति इति वयं जानीमः। अग्रे च पठिष्यामः। तद्धितप्रकरणे एव अत्र पठिष्यते अग्रे। सम्यक्। तत्र अग्रे उच्यते सप्तम्यन्तात् साधुरित्यर्थे यत् स्यात् इत्यर्थः। सप्तम्यन्तात् साधुः नाम तत्र साधुः। सप्तम्यन्तं कुतः गृहीतं तत्र इत्यस्मात् गृहीतं यतः तस्मिन् अर्थे तत्र सप्तम्यर्थे तत्र प्रत्ययो भवति अतः
यत् स्यात् नाम यत् इति प्रत्ययो भवति इत्यर्थः। एवं खलु। साधुः अर्थात् तदेव उत्तमः, प्रवीणः, योग्यः। तद् वक्ष्यते अग्रे, व्याख्यातः वक्ष्यते, तत्र उदाह्रियते। मूले पश्यन्तु, व्याख्याता तत्र इङ्गितं करोति। अग्र्य इति मूले पश्यन्तु, अग्रे साधुः अग्र्यः इति। तत्र अग्रे इति सप्तम्यन्तात् साधुः इत्यस्मिन् अर्थे यत् प्रत्ययः अग्र य अलोपः अग्रु य अग्र्य सुप्रत्ययः सस्य ऋत्वे विसर्गे सति अग्र्यः इति रूपं सिद्धं भवति। सम्यक् कथयति। साधुरत्र प्रवीणः गृह्यते, न तु हितः। नाम प्रवीणार्थे अत्र साधुशब्दः गृह्यते, हितार्थे तु न। कुतः? तत्र तस्मै हितम् इति वक्ष्यमाणत्वात् इति। एवं खलु। हितार्थे तु तस्मै हितम् अग्रे अग्रे वक्ष्यते, प्रत्ययान्तरं तत्र वक्ष्यते। अतः अत्र प्रवीणार्थः एव ग्राह्यः, हितार्थस्तु न ग्राह्यः इति भावः। सम्यक्। उदाहरणान्तरमपि मूले दत्तम् अस्ति, सामसु साधुः सामान्यः इति। सामसु नाम सामसु प्रवीणः, तेषां गायनादौ। एवं खलु। अतः सामन् इति शब्दात् यत् प्रत्ययः सामन् या, तत्र नस्तद्धितेन लोपः प्राप्तः भवति, परन्तु ये चाभावक्रमणोः इत्यनेन तत्र टेर्लोपः न भवति। सामन्य सामान्य सुप्रत्ययः सस्य ऋत्वे विसर्गस्य सामान्यः इति रूपं भवति। एवं खलु। इति आम् उक्तमेव, मूलेपि उक्तं खलु, ये चाभावकर्मणोः इति प्रकृतिभावः। सम्यक्। अग्रे कर्मण्यः, कथं विग्रहः? कर्मणि साधुः नाम निपुणः। कर्मन् इति शब्दात् यति सति कर्मन् य, अत्रापि तदेव, ये चाभावकर्मणोः इत्यनेन टेः लोपः न भवति, तत् समर्थव्यम्। अतः कर्मन् य कर्मण्य अणत्वं भवति, अटकुवाङ्मम् इत्यनेन कर्मण् य कर्मण्य सुप्रत्ययः सस्य ऋत्वे विसर्गे सति कर्मण्यः इति सिद्ध्यति। ततः शरण्यः इति, तत्र शरणे साधुः नाम शरणादिदाने अयं साधुः इत्यर्थः। शरण इति शब्दात् यत् प्रत्ययः शरण, तत्र ण इत्यत्र यः वर्तते तस्य अकारः यस्य इत्यनेन लुप्यते। शरण य शरण्य सुप्रत्ययः सस्य ऋत्वे विसर्गे सति शरण्यः इति सिद्धं भवति। एवं खलु। शरणे साधु नाम कस्यचित् शरणे यः साधुः भवति, प्रवीणः भवति, नाम शरणं गृहीतुं प्रवीणः भवति इत्यपि वक्तुं शक्यते। शरणदाने एव साधुः, यतः शरणे इति तत्र सप्तमी उच्यते, सा सप्तमी तु कथञ्चिदपि तत्र अधिकरणत्वं प्राप्तुं शक्नोति एव खलु। शरणस्य दानार्थः एव तत्र गृहीतुं न शक्यते। शरणं प्रति यः आगतः वर्तते सोऽपि तत्र भवितुम् अर्हति खलु। तस्यापि तत्र प्रसङ्गानुरोधेन ग्रहणं भवितुम् अर्हति खलु। अस्तु, इति अयं विशेषः तत्र साधुः इति सूत्रगतः वर्तते। समीचीनम्। अग्रिमम् अत्र सूत्रं पठामः। सूत्रं वर्तते प्रतिजनादिभ्यः खञ् इति। तत्र प्रतिजनादिभ्यः इति एकं पदं वर्तते, पञ्चम्यन्तं खञ् इति प्रथमान्तं भवति। प्रतिजनः आदिः येषां ते प्रतिजनादयः तेभ्यः प्रतिजनादिभ्यः पञ्चम्यन्तमित्युक्तमेव, खञ् इति प्रथमान्तम् इत्यपि उक्तमेव। प्रकृते तत्र साधुः इति समग्रं सूत्रम् अनुवर्तते। प्रत्ययः परश्च ज्ञाप्रातिपदिकात् तद्धिताः समर्थानां प्रथमाद्वा
इति च अत्र लभ्यते। सम्यक्। ततः सूत्रार्थं पश्यामः। व्याख्याता कथयति तत्र साधुः इत्येव, नाम तदनुवर्तते एव। कथयति सप्तम्यन्तेभ्यः एभ्यः केभ्यः प्रतिजनादिगणे पठितेभ्यः शब्देभ्यः, तं गणं वयम् अधुना पठिष्यामः। साधुः इत्यर्थे खञ् स्यात् इत्यर्थः, नाम साधुः इत्यस्मिन् अर्थे खञ् प्रत्ययो भवति इति भावः। सम्यक्। तर्हि प्रतिजनादिगणे के शब्दाः इति चेत् पठ्यन्ते, श्रूयन्तां। प्रतिजन इदंयुग संयुग समयुग परयुग परकुल परस्यकुल अमुष्यकुल सर्वजन विश्वजन महाजन पञ्चजन एते शब्दाः तत्र वर्तन्ते प्रतिजनादिगणे। अग्रे कथयति व्याख्याता प्रातिजनीन इति। मूले पश्यन्तु, प्रातिजनीनः तत्र विग्रहः कृतः मूले। प्रतिजनं साधुः प्रातिजनीनः। प्रतिजनविषये कथयति अग्रे व्याख्याता। प्रतिजनम् इति वीप्सायां व्ययीभावः। वीप्सायामत्र व्ययीभावो वर्तते। तत्र साधुरित्यर्थः, नाम प्रतिजनं साधुः, तत्र सप्तम्यन्तम् अपि प्रतिजनम् इति भवितुम् अर्हति। तृतीया सप्तम्योर्बहुलमिति चेत् प्रतिजने साधुः इत्यपि वक्तुं शक्नुमः। तर्हि तत्र प्रतिजन यत् नैव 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 एतेन सूत्रेण खञ् प्रत्ययः क्रियते खलु। यत्तु न भवति अत्र, यतः अपवादः एषः खञ्। प्रतिजन खञ् मित्वात् आदिवृद्धिः आदौ तत्र ईनादेशः। प्रतिजन ईन आदिवृद्धिः प्रातिजन ईन अलोपः प्रातिजन ईन प्रातिजनीन इति रूपं सिद्धं भवति। सुप्रत्ययः सस्य ऋत्विसर्गः प्रातिजनीनः। अग्रे कथयति एवं वैश्वजनीनः। मूले पश्यन्तु, द्वितीयम् अग्रिमं रूपं वैश्वजनी। ततः पूर्वं सार्वजनीनः इति उक्तम् अस्ति। सर्वजनं साधु नैव, सर्वजने साधुः अथवा सर्वजनेषु साधुः इत्यपि खलु विग्रहः भवितुम् अर्हति किल। एवं सर्वजनेषु साधुः यः सः सार्वजनीनः। तर्हि सर्वजनशब्दात् खञ् प्रत्ययः ईनादेशः आदिवृद्धिः अलोपः सार्वजनीन सुप्रत्ययः सस्य ऋत्विसर्गे सति सार्वजनीनः इति सिद्ध्यति। तदनन्तरं तृतीयं यदुदाहरणं मूले दत्तं तद्विषये व्याख्याता कथयन् अस्ति। एवं वैश्वजनीनः विश्वजनेषु साधुः यः सः वैश्वजनीनः भवति। विश्वजनशब्दात् खञ् प्रत्ययः ईनादेशः आदिवृद्धिः अलोपः वैश्वजन ईन वैश्वजनीन सुप्रत्ययः सस्य ऋत्विसर्गे सति वैश्वजनीनः इति रूपं सिद्धं भवति। समीचीनम् इति अयं विशेषः अस्मिन् सूत्रे वर्तते। अग्रिमं सूत्रं पश्यामः। सूत्रं वर्तते भक्ताण्णः इति। भक्तात् इति पञ्चम्यन्तं पञ्चमीविभक्तेः एकवचनान्तं भवति। णः सन्धिवशात् भक्ताणः नाम तत्र अर्धणकारः मध्ये श्रूयते। वस्तुतः भक्तात् तकारः सः। णः णः इति प्रथमान्तं। प्रकृते तत्र साधुः इत्यनुवर्तते प्रत्ययः परश्च न्याप्रातिपदिकात् तद्धिताः समर्थानां प्रथमाद्वा एते च सर्वेपि अनुवर्तन्ते। समीचीनम्। तत्र सूत्रार्थं पश्यन्तु। सप्तम्यन्तात् साधुरित्यर्थ इति शेषः, नाम सप्तम्यन्तात् अस्मात् नाम कस्मात् भक्तात् भक्त इति शब्दात् साधुः इत्यस्मिन् अर्थे अणप्रत्ययो भवति इत्यर्थः। समीचीनम्। अतः भक्त अण इत्यस्य अवशिष्यते। आदिवृद्धि भाक्त
यस्येति चैतन्येन अलोपः भाक्त् अभाक्ता तदनन्तरं सुप्रत्ययः सस्य ऋत्वे विसर्गे सति भाक्तः इति रूपं सिद्धं भवति। सम्यक्। तदनन्तरम् अत्र अस्मिन् सूत्रे एतावानेव विशेषः। एवं नाम विग्रहः कथं, परन्तु भक्ते साधवः भाक्ताः शालयः। मूले उदाहरणं न पठितं मया, पठामि। भक्ते साधवः भाक्ताः शालयः इति। एवं खलु। भक्ते नाम भक्तं नाम किं भवति? अन्नं। तत्र साधवः इमे शालयः, तदर्थम् उपयुक्ताः। अत्र प्रावीण्यार्थः एव न, उपयुक्तार्थोऽपि ग्राह्यः। साधुशब्दस्य बहवः अर्थाः भवन्ति। एवं खलु। उपयुक्ताः एते शालयः, अतः एते भाक्ताः वर्तन्ते। भक्तशब्दात् णप्रत्ययः सति भाक्ता। शालिशब्दः पुंसि, अतः तत्र भाक्ताः इति जसि परतः सवर्णदीर्घे सति भाक्ताः इति रूपं तत्र सिद्धं भवति इत्यर्थः। समीचीनम्। अस्मिन् सूत्रे तावानेव विशेषः। अग्रे सूत्रमुच्यते परिषदो ण्यः इति। तत्र परिषदः इति पञ्चम्यन्तं, ण्यः इति प्रथमान्तं। सम्यक्। तत्र साधुः इति सूत्रम् अनुवर्तते। प्रत्ययः परश्च ज्ञाप्रातिपदिका तद्धिताः समर्थानां प्रथमाद्वा इति सर्वमपि अनुवर्तते। सूत्रार्थः उच्यते व्याख्यात्रा। सप्तम्यन्तात् साधुः इत्यर्थ इति शेषः। नाम परिषद् इति शब्दात् सप्तम्यन्तात् साधुः इत्यस्मिन् अर्थे ण्यप्रत्ययः भवति इत्यर्थः। उदाह्रियते। मूले पश्यन्तु। पारिषद्यः, परिषदि साधुः। एवं खलु। सः पारिषद्यः इति भवति। परिषद् शब्दात् णप्रत्ययः, तस्य य अवशिष्यते, सः णित्, अतः आदिवृद्धिः। पारिषद् य, पारिषद्य सुप्रत्ययः सस्य ऋत्वे विसर्गे सति पारिषद्यः इति रूपं सिद्धं भवति। अग्रे व्याख्यातः कथयति योगेति। मूले पश्यन्तु। परिषद् इति योगविभागाणोऽपि नाम परिषदः इति एकं रूपं कुर्मः, इति एकं सूत्रं कुर्मः, ण्यः इति अपरं सूत्रं कुर्मः। परिषदः, तर्हि प्रथमं सूत्रं यद् वर्तते तत्र भक्ताण्णः इत्यस्मात् णप्रत्ययम् आनयामः। एवं खलु। तदेव कथयति व्याख्यातः। परिषदः इति प्रथमो योगः, योगः नाम सूत्रम् इति प्रथमं सूत्रं कथयति। परिषदो णः स्यादित्यर्थः। यतः गतसूत्रात् णप्रत्ययम् आनयामः, अतः किं रूपं सेत्स्यति? परिषद् ण आदिवृद्धिः। पारिषद् ण इत्यस्य अवशिष्यते खलु। पारिषद् पारिषद, ततः सुप्रत्ययः सस्य ऋत्वे विसर्गे सति पारिषदः इति रूपं सिद्धं भवति। समीचीनम्। ततः अग्रे गते। ततः ण्यः इति द्वितीयो योगः। सम्यक् वा न वा? तर्हि परिषदशब्दात् ण्यप्रत्ययः भवति इति द्वितीयस्य सूत्रस्य अर्थः तत्र कर्तव्यः। एवं खलु। तत्र उदाहरणं सेत्स्यति परिषदो ण्यः, क्षन्तव्यः। तत्र सूत्रार्थः सेत्स्यति परिषदो ण्यः स्यादित्यर्थः। एवं खलु। परिषद् इत्यस्मात् शब्दात् ण्यप्रत्ययो भवति इति। तर्हि पारिषद् य पारिषद्य इति रूपम् अस्माभिः साधितमेव, तद् इदं सेत्स्यति। सम्यक्। कुतः योगविभागः? यतः तत्र साधुः इत्यस्मिन् अर्थे रूपद्वयम् अपेक्षितं। परिषदोणः इति सूत्रद्वयं वर्तते। अस्माभिः पूर्वमपि इदं सूत्रं वर्तते, परन्तु तत्र भिन्नार्थः आसीत् इति स्मर्तव्यम्। सम्यक्। अत्र तु तत्र साधुः इत्यस्मिन् अर्थे पारिषद्यः इत्यपि रूपम् अपेक्षितं, पारिषदः इत्यपि रूपम् अपेक्षितम्, अतः योगविभागः अत्र आश्रीयते इति भावः। सम्यक्। इति एतावान् विशेषः एतत् सूत्रगतः भवति। अद्यतनपाठः अत्रैव उपसंह्रियते। अत्रैव मङ्गलं कुर्मः। मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च तत्र
अस्माकं क्रमे तद्धितेषु प्राग्हितीयप्रकरणस्य अथवा यदधिकारप्रकरणस्यास्य तृतीयः एषः पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।